भारतस्य अध्यक्षतायां G20 समूहस्य सम्मेलनद्वयम् अद्य मुम्बई बेंगलुरु नगरयोः समारप्स्यते। मुम्बई विकासकार्यसमूहस्य मन्त्रणायाः अध्यक्षतां करिष्यति। बेंगलुरु नगरं च वित्तकेन्द्रीयबैङ्कस्य प्रतिनिधीनां मन्त्रणाम् आयोजयिष्यति। प्रधानमंत्री अद्य श्री अरबिन्दो वर्यस्य 50-अधिकैकशततमे जयन्ती कार्यक्रमे दृश्यश्रव्यमाध्यमेन भागं ग्रहीष्यति। अत्र श्री अरबिन्दो वर्यस्य सम्माने एकस्य स्मारकफलकस्य प्रैषपत्रस्य चापि अनावरणं करिष्यति प्रधानमंत्री। विदेशमन्त्री अद्य द्विदिनात्मिकीं यात्राम् उद्दिश्य अमेरिकां याति। तत्र न्यूयॉर्क नगरे संयुक्तराष्ट्रसुरक्षापरिषदः कार्यक्रमयोः अध्यक्षतां करिष्यति। संयुक्तराष्ट्रमुख्यालये महात्मगान्धिनः आवक्षप्रतिमायाः अनावरणमपि करिष्यति। संसदः शीतकालीनसत्रे अद्य नैकेषु महत्वपूर्णेषु विधेयकेषु चर्चा विधास्यति। लोकसभायां केन्द्रीय सहकारितामन्त्री ऐषमः बहुराज्य सरकारी सोसाइटी इति संशोधनविधेयके चर्चार्थं प्रस्तावं प्रस्तोष्यति। राज्यसभायामपि अनेकानि महत्वपूर्णानि विधायकार्याणि सूचीबद्धानि सन्ति। संसद भवने आतंकी आक्रमणस्य अद्य 21तम वर्षपूर्तिः अस्ति। 2001 डिसेम्बर मासस्य 13 दिनाङ्के पाकिस्तानतः आगतवन्तः 5 आतङ्कवादिनः लोकतन्त्रस्य पवित्रमन्दिरे संसद भवने आक्रमणं कृतवन्तः। देशस्य वीरपुत्रेभ्यः अद्य संसद भवने श्रद्धाञ्जलिं प्रदास्यते। जम्मूकश्मीरे आतङ्कवादस्य विरोधे कठोरपदक्षेपः। एतस्मिन् वर्षे महत्संख्यायाम् आतङ्कवादिनः सुरक्षाबलैः मारिताः। जम्मूकश्मीरस्य आरक्षिमहानिदेशकेन दिलबाग सिंहेन उक्तं यत् यः कोऽपि आतङ्कमार्गम् आश्रयिष्यति जनाः दीर्घकालं यावत् नैव स्थास्यन्ति। FIH हॉकी विमेन्स नेशन लीग स्पर्धा भारतेन जापान दलं 2-1 अंकान्तरालेन पराजितम्। इत्थं पूल बीत्यस्य शीर्षं प्राप्तवत् भारतीय महिला हॉकी दलम् श्वः दक्षिण अफ्रीका दलेन सह स्पर्धिष्यते। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। भारतस्य अध्यक्षतायां G20 समूहस्य महत्वपूर्णं सम्मेलनद्वयम् अद्य मुम्बई बेंगलुरु नगरयोः समारप्स्यते। तत्र मुम्बई विकासकार्यसमूहस्य मन्त्रणायाः अध्यक्षतां करिष्यति। तत्रैव बेंगलुरु नगरं वित्तकेन्द्रीयबैङ्कस्य प्रतिनिधीनां मन्त्रणाम् आयोजयिष्यति। भारतीय अध्यक्षतायां G20 समूहान्तर्गतं विकासकार्यसमूहस्य प्रथमा मन्त्रणा अद्य मुम्बई नगरे आयोजयिष्यते। अत्र सम्मेलने सहभागं कर्तुम् आगम्यमानानां प्रतिनिधीनां स्वागतार्थं सर्वात्मना सज्जम् अस्ति मुम्बई नगरम्। तत्रैव केन्द्रीय वित्तमन्त्रालयेन अथ भारतीय रिजर्व बैंक द्वारा आयोक्ष्यमाणा प्रथमा G20 समूहस्य मन्त्रणा अद्य बेंगलुरु नगरे आरप्स्यते। त्रिदिनात्मके अत्र सम्मेलने केन्द्रीय वित्तमन्त्रालयस्य भारतीय रिजर्व बैंकस्य च प्रतिनिधयः भागं ग्रहीष्यन्ति। अत्र सम्मेलने वित्तीय प्रकरणेषु चर्चा भविष्यति। द्वयोः सम्मेलनयोः अनेके वैश्विक समाह्वानपरकाः विषयाः चर्चिष्यन्ते। प्रधानमन्त्री नरेन्द्र मोदी अद्य दृश्यश्रव्यमाध्यमेन श्री अरबिन्दो वर्यस्य 50-अधिकैकशततमीं जयन्तीम् आलक्ष्य आयोक्ष्यमाणे कार्यक्रमे भागं ग्रहीष्यति। स्वतन्त्रतायाः अमृतमहोत्सवस्य अन्तर्गतं पुदुच्चेर्याः कम्बन कलाई संगमे कार्यक्रमस्य आयोजनं भविष्यति। प्रधानमन्त्री मोदी कार्यक्रमे श्री अरबिन्दो वर्यस्य सम्माने एकस्य स्मारकफलकस्य प्रैषपत्रस्य च अनावरणं करिष्यति। एतस्मिन् अवसरे प्रधानमन्त्री मोदी तत्र एकां सभामपि सम्बोधयिष्यति, यस्यां सकलदेशात् श्री अरबिन्दो वर्यस्य अनुयायिनः सम्मिलिताः भविष्यन्ति।
ज्ञेयं यत् श्री अरबिन्दो वर्यस्य जन्म नवदशशताब्दस्य 270तमे वर्षे अगस्त मासस्य 15 दिनाङ्के अभवत्। श्री अरबिन्दो वर्यः एकः दूरदर्शी महापुरुषः आसीत्। स्वतन्त्रतायाः संग्रामे तेषां महद् योगदानम् आसीत्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य द्विदिनात्मिकीं यात्राम् उद्दिश्य अमेरिकां याति। विदेशमन्त्री तत्र न्यूयॉर्क नगरे भारतस्य संयुक्तराष्ट्रसुरक्षापरिषदः द्वयोः उच्चस्तरीय कार्यक्रमयोः अध्यक्षतां करिष्यति। एषः कार्यक्रमः भारतस्य अध्यक्षतायाम् आयोज्यते। अत्रान्तरे एस जयशंकरः संयुक्तराष्ट्रमुख्यालये महात्मगान्धिनः आवक्षप्रतिमायाः अनावरणम् अपि करिष्यति। एषा प्रतिमा संयुक्तराष्ट्राय भारतपक्षतः एकः उपहारः भविष्यति। विदेशमन्त्री शान्तिसैनिकानां विरोधे अपराधनिवारणाय एकः मैत्री समूहः अपि समारप्स्यते। ह्यः विदेशमन्त्री डॉक्टर एस जयशंकरः संयुक्तारबामीराते आयोजितस्य इंडिया ग्लोबल फोरम UAE 22,200 इत्येतस्य मञ्चस्य उद्घाटनं कृतवान्। एतस्मिन् मञ्चे भारतस्य संयुक्त अरब अमीरातस्य अन्यदेशानां च प्रमुखाः नेतारः व्यापार कलाक्षेत्रयोः जनाः भागं भजन्ति। अत्रावसरे विदेशमन्त्रिणा उक्तं यत् सर्वाधिकाः भारतीयनागरिकाः संयुक्त अरब अमीराते सन्ति। When I look at the return of history and the relationships which will go forward in the coming days, I certainly would rank the India-UAE relationship very high in that. And there are many reasons. I think the two very obvious ones are one, of course, the UAE is today India's third largest trade partner. It is our second largest export market. And the second, that more Indian citizens live in UAE than in any other country abroad. So whether we are talking people or whether we are talking business, this country has a particular salience in our perspectives. संसदः शीतकालीन सत्रे अद्य नैकेषु महत्वपूर्णेषु विधेयकेषु चर्चा विधास्यते। लोकसभायां केन्द्रीय सहकारिता मन्त्री अमित शाहः अद्य ऐषमः बहुराज्य सहकारी सोसाइटी इति संशोधन विधेयके चर्चार्थं प्रस्तावं प्रस्तोष्यति। एतदतिरिच्य सोमवासरे अवशिष्टेषु विधेयकेषु अपि चर्चा करिष्यते। तत्रैव राज्यसभायामपि अनेकानि महत्वपूर्णानि विधायिकार्याणि सूचीबद्धानि सन्ति। केन्द्रीय मन्त्री अर्जुन मुण्डा अनुसूचित जाति अनुसूचित जनजाति संविधान आदेशस्य द्वितीयं संशोधन विधेयकम् अवलम्ब्य चर्चा प्रस्तावं प्रस्तोष्यति। अत्र प्रस्तावे उक्त विधेयकं पारितं भवेत् इत्येतस्य प्रयासः भविष्यति। एतदतिरिच्य किरेन् रिजिजूः ऐषमः नवदिल्ली अन्ताराष्ट्रिय माध्यस्थम केन्द्र संशोधन विधेयकम् अनुमोदनार्थम् उपस्थापयिष्यति। संसद भवने संजातस्य आतंकि आक्रमणस्य अद्य 21तम वर्षपूर्तिः अस्ति। 2001 वर्षस्य डिसेम्बर मासस्य 13 दिनाङ्के पाकिस्तानतः आगतवन्तः 5 आतंकवादिनः लोकतन्त्रस्य पवित्रमन्दिरे संसद्भवने आक्रमणं कृतवन्तः आसन्। एतत् आक्रमणं संसदः शीतकालीन सत्रस्य काले अभवत्। एतस्मिन् आक्रमणे सुरक्षाबलानां 9 सैनिकाः देशस्य रक्षायै स्वप्राणाहुतिं दत्तवन्तः। देशस्य एतेभ्यः वीरपुत्रेभ्यः अद्य संसद्भवने श्रद्धाञ्जलिः प्रदास्यते। जम्मूकश्मीरे आतंकवादस्य विरोधे कठोर पदक्षेपः। एतस्मिन् वर्षे महत् संख्यायाम् आतंकवादिनः सुरक्षाबलैः मारिताः। जम्मूकश्मीरस्य आरक्षि महानिदेशकेन दिलबाग सिंहेन उक्तं यत् यः कोऽपि आतंकमार्गम् आश्रयिष्यति ते जनाः दीर्घकालं यावत् नैव स्थास्यन्ते। साल के अंदर फॉरेन टेररिस्ट 56 का सफाया हुआ है, जो लार्जेस्ट नंबर है पिछले बहुत सारे सालों में। और इसी तरीके से अभी अगर इस साल मान लीजिए कि 109 मिलिटेंट पैदा हुए, उसमें 86 का सफाया हो चुका है, 23 सिर्फ बचे हैं। तो जो मिलिटेंसी के रास्ते पे जाएगा उसकी उम्र लंबी नहीं है।
गुजराते भारतीय जनता पार्टी दलस्य नेता भूपेन्द्र पटेलः गतदिने राज्यस्य मुख्यमन्त्रित्वेन द्वितीयवारं शपथं गृहीतवान्। गान्धीनगरस्य हेलीपैड प्राङ्गणे आयोजिते भव्यसमारोहे राज्यपालः आचार्य देवव्रतः तं पदगोपनीयतायै प्रतिज्ञापितवान्। मुख्यमन्त्रिणा समं 16 अन्ये मन्त्रिमण्डलीयाः मन्त्रिणः चापि प्रतिज्ञापिताः। तत्र नूतन मन्त्रिपरिषदि 8 केन्द्रीयमन्त्रिणः, 6 राज्यमन्त्रिणः अथ 2 मन्त्रिणौ स्वतन्त्रप्रभारयुताः राज्यमन्त्रिणः भविष्यन्ति। नवे मन्त्रिमण्डले एका महिला सदस्या अपि समाहिता अस्ति। शपथग्रहणसमारोहे प्रधानमन्त्री नरेन्द्र मोदी, अमित शाहः, स्मृति ईरानी, मनसुख माण्डविया सहिताः अनेके केन्द्रीयमन्त्रिणः अथ भाजपाशासितराज्यानां मुख्यमन्त्रिणः सहभागितां कृतवन्तः। बिहार विधानसभायाः शीतकालीन सत्रम् अद्य प्रभृति आरप्स्यते। दिसम्बर मासस्य 19 दिनाङ्कं यावत् शीतकालीन सत्रे 5 उपवेशनानि भविष्यन्ति। सदने अद्य प्रवर्तमान वित्तीयवर्षस्य अनुपूरकम् आयव्ययपत्रकम् उपस्थापयिष्यते। भारतीय जनता पार्टी इत्येतत् विपक्षिदलं कानून व्यवस्थायाः विकासस्य, युवजनेभ्यः वृत्तेः प्रकरणेषु च राज्यप्रशासनस्य विरोधे आक्षेपं कर्तुं शक्नोति। विधानसभाध्यक्षः अवध बिहारी चौधरी सर्वेभ्यः दलेभ्यः आग्रहं कृतवान् यत् सदनस्य सञ्चालनं सुचारुरूपेण भवेत्, येन सार्वजनिकमहत्त्वस्य प्रकरणानि आधिक्येन चर्चयेयुः। नौसेना प्रमुखः एडमिरल आर हरिकुमारः अद्य चतुर्दिनात्मिकीं यात्राम् उद्दिश्य श्रीलङ्कां गमिष्यति। सः तत्र दिसम्बर 15 दिनाङ्के एकस्मिन् कमीशनिंग परेड इति सैन्यप्रयाणे मुख्यातिथित्वेन अथ समीक्षा अधिकारित्वेन सम्मिलितः भविष्यति। एषः सैन्यप्रयाणकार्यक्रमः श्रीलङ्का नौसेनायाः अथ सामुद्रिक अकादमी द्वारा त्रिङ्कोमाल्याम् आयोज्यते। निजयात्रावधौ नौसेना प्रमुखः श्रीलङ्कायाः वरिष्ठ राजनीतिकैः अथ रक्षानेतृत्वैः समं वार्ताः समाचरिष्यति। सममेव श्रीलङ्कायाः सशस्त्रबलानाम् अन्य रक्षाप्रतिष्ठानानाम् अपि यात्रां करिष्यति। सममेव सः विभिन्न द्विपक्षीय रक्षासहयोग गतिविधीनां प्रगतिं चापि समीक्षिष्यति। नौसेना प्रमुखस्य एषा यात्रा श्रीलङ्कादेशेन समं विशेषतया सामुद्रिक क्षेत्रे द्विपक्षीय रक्षासहयोगम् इतोपि वर्धयिष्यति। अरुणाचल प्रदेशस्य तवांग सेक्टर इत्येतस्मिन् क्षेत्रे सूत्रानुसारं दिसम्बर मासस्य 9 दिनाङ्के भारतीय नौसेनायाः चीनस्य PLA इत्येतस्याः सेनायाः च मध्ये संघर्षस्य सूचना आगता अस्ति। अस्मिन् संघर्षे अस्माकं सैनिकाः वीरतायाः भद्रं प्रदर्शनं कृतवन्तः। संघर्षे केचन जनाः सामान्यरूपेण व्रणिताः अपि जाताः। घटनायाः अनन्तरं पक्षद्वयं घटनास्थलतः अपसारितम्। तदनन्तरं सेनायाः अधिकारिणां मध्ये फ्लैग मीटिंग इत्येतत् उपवेशनम् अपि सञ्जातम्। FIH हॉकी विमेन्स नेशन लीग स्पर्धा भारतेन जापान दलं 2-1 इति अंकान्तरालेन पराजितम्। इत्थं पूल बी इत्यस्य शीर्षं प्राप्तवत् भारतीय महिला हॉकी दलं श्वः दक्षिण अफ्रीका दलेन सह स्पर्धिष्यते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।